ॐ श्री दुर्गायै नमः। अथ श्री दुर्गा सप्तशती प्रथमोऽध्यायः। विनियोगः। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः, महाकाली देवता, गायत्री छन्दः, नन्दाशक्तिः, रक्तदन्तिका बीजम्, अग्निस्तत्त्वं, ऋग्वेदः स्वरूपम्। श्री महाकाली प्रीत्यर्थे प्रथम चरित्र जपे विनियोगः। ध्यानम्। ॐ खड्गं चक्र गदेषु चाप परिघान् शूलं भुशुण्डिं शिरः, शङ्खं संदधतिं करैस्त्रि नयनां सर्वाङ्गभूषावृतां, नीलाश्मद्युतिमास्यपाद दशकां सेवे महाकालिकां, यामस्तोत्स्वपिते हरो कमलजो हन्तुं मधुं कैटभम्। ॐ नमः चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच। सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः, निशामय तदुत्पत्तिं विस्तराद् गदतो मम, महामायानुभावेन यथा मन्वन्तराधिपः, स बभूव महाभागः सावर्णिस्तनयोरवेः, स्वारोचिषेऽन्तरे पूर्वं चैत्रवंशसमुद्भवः, सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले, तस्य पालयतः सम्यक् प्रजाः पुत्रानिवोरसान्, बभूवुः शत्रवो भूपाः कोलाविध्वंसिनस्तदा, तस्य तैर्भवद्युद्ध मतिप्रबलदण्डिनः, न्यूनैरपि सतैर्युद्धे कोलाविध्वंसिभिर्जितः, ततः स्वपुरमायातो निजदेशाधिपोऽभवत्, आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः, अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः, कोशो बलं चापहृतं तत्रापि स्वपुरे ततः, ततो मृगया व्याजेन हृतस्वाम्यः स भूपतिः, एकाकी हैमारुह्य जगाम गहनं वनम्, स तत्राश्रममद्राक्षीद् द्विजवर्यस्य मेधसः, प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितं, तस्थौ कञ्चित् कालञ्च मुनिना तेन सत्कृतः, इतश्चेतश्च विचरन्स् तस्मिन् मुनिवराश्रमे, सोचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनः, मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत्, मद्भृत्यैस्तैरसद्भृत्यैर्धर्मतः पाल्यतेन वा, न जाने स प्रधानो मे शूरहस्ती सदा मदः, मम वैरिवशं यातः कान् भोगानुपलप्स्यते, ये ममानुगता नित्यं प्रसादधनभोजनैः, अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृताम्, असंयग्यशीलैस्तैः कुर्वद्भिः सततं व्ययम्, सञ्चितः सोऽतिदुःखेन क्षयं कोशो गमिष्यति, एतच्चान्यच्च सततं चिन्तयामास पार्थिवः, तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श सः, सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेत्रकः, सशोक इव कस्मात्त्वं दुर्मणा इव लक्ष्यसे, इत्याकर्ण्य वचस्तस्य भूपतेः प्रणयोदितं, प्रत्युवाच सतं वैश्यः प्रश्रयावनतो नृपम्, वैश्य उवाच समाधिर्नाम वैश्योः मुत्पन्नो धनिनां कुले, पुत्रदारैर्निरस्तश्च धनलोभाद् साधुभिः, विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनं, वनं व्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः, सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकां, प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः, किं नु तेषां गृहे क्षेमं किं नु साम्प्रतं, कथं ते किं न सद्वृत्ता दुर्वृत्ताः किं नु मे सुताः। राजोवाच गैर्निरस्तो भवां लुब्धैः
पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेहं नुबध्नाति मानसं। वैश्य उवाच एवमेतद्यथा प्राह भवान् स्मद्गतं वचः। किं करोमि न बध्नाति मम निष्ठुरतां मनः। यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः। किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु। तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते। करोमि किं यन्न मनस्तेष्वप्रीतिषु निष्ठुरम्। मार्कण्डेय उवाच ततस्तौ सहितो विप्र तं मुनिं समुपस्थितौ। समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः। कृत्वा तुतो यथा न्यायं यथार्हं तेन संविदम्। उपविष्टो कथाः काश्चित् चक्रतुर्वैश्य पार्थिवौ। राजोवाच भगवंस्त्वामहं प्रष्टुमिच्छामेकं वदस्व तत्। दुःखाय यन्मे मनसः स्वचित्तायत्ततां विना। मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम। अयं च निकृतः पुत्रैर्दारैर्भित्तैस्तथोक्षितः। स्वजनेन च सन्त्यक्तस्तेषु हार्दि तथाप्यति। एवमेष तथाहं च द्वावप्यत्यन्तदुःखितो। दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसो। तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि। ममास्य च भवत्येषा विवेकान्धस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे। विषयश्च महाभाग याति चैवं पृथक् पृथक्। दिवान्धाः प्राणिनः केचित् रात्राबन्धास्तथा परे। केचित् दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः। ज्ञानिनो मनुजाः सत्यं किन्तु तेन हि केवलम्। यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः। ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां। मनुष्याणां च यत्तेषां तुल्यमन्यत्तथोभयोः। ज्ञानेऽपि सति पश्येतां पतङ्गां छावचंचुषु। कर्णमोक्षादृतान्मोहात् पीड्यमानानपि क्षुधा। मानुषामनुजव्याघ्र साभिलाषाः सुतान् प्रति। लोभात् प्रत्युपकाराय नन्वेतां किन्न पश्यसि। तथापि ममतावर्ते मोहगर्ते निपातिताः। महामायाप्रभावेण संसारस्थितिकारिणा। तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः। महामाया हरश्चैषा तया सम्मोह्यते जगत्। ज्ञानिनामपि चेतांसि देवी भगवती हि सा। बलादाकृष्य मोहाय महामाया प्रयच्छति। तया विसृज्यते विश्वं जगदेतच्चराचरम्। सैषा प्रसन्ना वरदा नृणां भवति मुक्तये। सा विद्या परमा मुक्तेर्हेतुभूता सनातनी। संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी। राजोवाच भगवन् का हि सा देवी महामायेति यां भवान्। ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज। यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा। तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदाम्बर। ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततं। तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम। देवानां कार्यसिद्ध्यर्थ माविर्भवति सा यदा। उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते। योगनिद्रां यदा विष्णुर्जगत्येकार्णवीकृते। आस्तिर्यशेषं भजत् कल्पान्ते भगवान् प्रभुः। तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ। विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ।
स नाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः। दृष्ट्वा तावसुरो जोग्रो प्रसुप्तं च जनार्दनं तुष्टावयोगनिद्रान्ता मेकाग्रहृदयस्थितः विबोधनार्थाय हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोर्तुलां तेजसः प्रभुः। ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वशटकारः स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव संध्या सावित्री त्वं देवी जननी परा त्वयैर्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्री त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टि त्वं शान्तिः शान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाण भुषुण्डी परिधायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सद्सद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पातयति यो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णुः शरीरग्रहण महमीशान एव च कारितास्ते यतोतस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वैरुदारैर्देवी संस्तुता मोहयैतो दुराधर्षा वसुरो मधुकैटभो प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रेतामस्य हन्तुमेतो महासुरो ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभो नेत्रास्य नासिका बाहु हृदयेभ्यस्तथोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथ स्तया मुक्तो जनार्दनः एकार्णवे हि शयनात् ततः स ददृशे च तौ मधुकैटभौ दुरात्माना वतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावत्तुं ब्रह्माणं जनितोद्यमौ समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तो वरोस्मत्तौ व्रेतामिति केशवं श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम वध्वावुभावपि किमन्येन वरेणात्र एतावद्यवृतं मम ऋषिरुवाच वञ्चिताभ्यामीति तदा सर्वमापोमयं जगत् विलोक्यं ताभ्यां गदितो भगवान् कमलेक्षणः आवाञ्जहिन यत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जगने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः।
ॐ